अध्याय विनियोगशि श्री उत्तरचरितस्य रुद्रऋषि महाश्रुतिदेवतानुष्टुप्छन्द भीमाशक्ति भ्रामरी बीजं सूर्यतत्त्वं सामवेदस्वरूपं महासरस्वतीप्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः ध्यानम्। ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुषायकं हस्तावजेदधिं घनान्दविलासितां सुतुल्यप्रभां गौरीदेवसमुद्भवां त्रिजगतामाधारभूतं महापूर्वमत्र सरस्वतीमनो भजे सम्बोधित्यादिनाम् ॐ क्लीं ऋषिर्वाय ॐ पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां सचीपतेः त्रिलोक्यं यज्ञभागश्च द्रुतमोदबलाश्रयात् तावेव सूर्यतां तद्वदधिकारं तथैन्दवं कुबेरमथयाम्यं च चक्राते वरुणस्य च तावेव पवनेद्धिं च चक्रोतु वह्निकर्मचम् ततो देवी देवा विनिधूता भ्रष्टराज्यपराजितः हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृतः महासुराभ्यां तां देवीं संस्मरन्त्यपराजितं तयास्माकं वरो दत्तो यथा पशु स्मृताखिलः भवतां नाशयिष्यामि तत्क्षणात् परमादयः इति कृत्वा मतिदेवा हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुः देव्यूचु नमो दिव्य महादिव्ये शिवाय शतं नमः नमो प्रकृतिभद्रायै निजाप्रणदास्मदां रुद्राय नमो नित्याय उज्ये नमो नमः ज्योत्स्नायै चन्द्ररूपिण्ये सुखाय शतं नमः कल्याणी वृणदां बुद्धिः सिद्धिः कुर्मो नमो नमः नैऋत्ये भूदां लक्ष्मी सर्वाण्येते नमो नमः दुर्गायै दुर्गपारायै साराये सर्वकारिण्ये ख्यात्यदे तदैव घोषणाये धूम्राये सततं नमः अतिसौम्यातिरुद्रायै नदास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै तेभ्ये कृत्ये नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शक्तिदा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्यतिविधीयते नमस्तस्यै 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 नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमः या देवी सर्वभूतेषु खिदारूपेण संस्थिता नमस्तस्यै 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 नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमः या देवी सर्वभूतेषु ख्यान्तिरूपेण संस्थिता नमस्तस्यै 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 नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमः या देवी सर्वभूतेषु गान्धिरूपेण संस्थिता नमस्तस्यै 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 नमः इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सतं तस्यै व्याप्तिदेवी नमो नमः चितिरूपेण या कृष्णमेतत् व्याप्य स्थिता जगत् नमस्तस्यै नमस्तस्यै नमः सुतासुरैः पूर्वमभीष्ट संशया तत्ता सुरेन्द्रेण दिनेषु सेविता करोतु सा न शुभहेतुरीश्वरी शुभानि भद्राण्यभियन्तु चावद या सम्पदं चोदित दैत्यतापीतैः रस्माभिरीशा च सुरेन्नमस्यते
या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदे भक्तिविनम्रमूर्तिभिः ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययो तातो ये जाह्नव्यानुपनन्दनं साब्रवीतान् सुरान् शुभ्रर्भ्रभिसूयतेऽत्रका शरीरकोशतश्चास्याः समुद्भूता ब्रवीचिवा श्रोत्रं ममैतत् क्रियते सम्बोधित्य निराकृते देवी समेति समरे निशुम्भेन पराजिते शरीरकोशात् तस्या पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततलोकेषु गीयते तस्य विनिर्गतायां तु कृष्णाभूत सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणं सुमनोहरं ददर्श चण्डमुक्तश्च भूत्यै शुम्भनिशुम्भयो दाभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काव्यास्ते स्त्री महाराज भासयन्ती हिमाचल नैव दातृ क्वचिद् रूपं दृष्टं केनचिद्रुतमं ज्ञायतां काव्यसौ देवी गृहीतां च सुरेश्वर स्त्रीरत्नमधिचाभङ्गी द्योतयन्ती दिशस्पृशा सा तु तिष्ठति दैतेन्द्र तां भवान् द्रष्टुमिहति यानि रत्नानि मणयो गजास्वादीनि वै प्रभो त्रैलोक्य तु समस्तानि सम्प्रातं भान्ति ते गृहे ऐरावत समानीतो गजरत्नं पुरन्दरात् पारिजात तरुश्चायं तथैवोच्चैः स्रवाय विमानं हंससंयुक्ते मेततिष्ठाति देङ्गणे रत्नभूतमिहानीतं यदासीद् वेदसोदं निधिरेष महापद्मः समानीतो धनस्वरा किञ्चिक्लीनिं ददौ चाब्दी मालामम्लानमङ्गजां छत्रं देवारुणं गे काञ्चन स्रावितिष्ठति तयोः स्यन्दनवरो य पुरासीत् प्रजापतिः मृत्योरुत्क्रान्तिदा नाम शक्तिरीश तया हृता पाशसलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यो मग्निशौचेरवाससि एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते श्रीरत्नमेषा कल्याणी त्वया कस्मान् गृह्यते ऋषिरुवाच निशमेति वच शुम्भ स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं दिव्यामासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् यथा चाभेति सम्प्रीत्या तथा कार्यं तया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति भीतिषु वने सा देवी तां तदप्राह स्मग्नं मधुरया गिरा दूतोवाच देवी दैत्ये सुरशुम्भ शैलोक्य परमेश्वर दूतयोऽहं प्रसीद
प्रसीतस्तेन तत्सकाशमिवागतः अव्याहताज्ञ सर्वसु य सदा देवयोनिषु निजिताखिलदैत्यारिः स यदाह शृणुष्वत मम त्रैलोक्यमखिलं मम देवावसानग यज्ञभागान् सर्वानुपश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वस्यान्यशेषतः तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनं क्षीरोदमथनो भूतमश्वरत्नं समामरैः उच्चैस्रवसंज्ञ तत्प्रणिपत्य समर्पितम्। ॐ यानि जान्यानि देवेषु गन्धर्वेषु रवेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने श्रीरत्नभूतां त्वं देवी लोके मन्यामहे वयं सा त्वं स्मानुपो यतो रत्नभूतो वयं मम्बामानुजम्बापि निशुम्भस्तुमुर्विक्रमं भजत्वं चञ्चलापाङ्गिं रत्नभूतासि वै यतः परमैश्वर्यमतुलं प्राप्यस्य श्रीमत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा येदं धार्यते जगत् देव्युवाच सत्यमुक्तं तया नात्रं मिथ्या किञ्चित् योदितं त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत्प्रतिज्ञा त्वं मिथ्या तत्क्रियते कथं सूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपो इति व्यपोहति यो मे प्रतिबलो लोके स मे वृद्धा भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः मं जित्वा किङ्क्रे चिरेणात्र पाणिं गृह्णातु मे लघु दुदुवाच अवलिप्तासि मयिवं त्वं देवी ब्रूहि समागत त्रैलोक्यका पुमां श्री दग्रे शुम्भ निशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवान् वै युधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वयेकिका इन्द्राद्या सकला देवा स्तस्तु येषां न संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रयासीस्य सम्मुखं स त्वां गच्छमय्ये मयो भक्ता पार्श्वं शुम्भ निशुम्भयोः केशाकर्षणनिधूत गौरवामागमिष्यसि देव्युवाच एवमेतद्बलिशुम्भो निशुम्भाश्चातिवा वीर्यवान् किं करोमि प्रतिज्ञा मे यदा नालोचिता पुरा स त्वं गच्छ मयोक्तं ते इति यदेतत्सर्वमादृतः ददाचक्ष्वा सुरेन्द्राय स च रुजुक्तं करोतु तदों। जय जय मार्कण्ड पुराणे सावनिके मन्वन्तरे देवी हे महात्मे दिव्याद संवादो ओम नमो कामान् पुनर्भवन्तु मनोदतां महादेव्यार्पणमस्तु। ओम षष्ठोम ओम ध्यानं नागा